बहुषु बहुवचनम्। बहुषु बहुवचनम्। बहुषु बहुवचनम्। द्व्येकयोर्द्विवचनैकवचने। द्वेकयोर्द्विवचनैकवचने। द्वेकयोर्द्विवचनैकवचने। कारके। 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 ध्रुवमपायेऽपादानम्। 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 भीत्रार्थानां भयहेतुः। भीत्रार्थानां भयहेतुः। भीत्रार्थानां भयहेतुः। पराजेरसोढः। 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 वारणार्थानामीप्सितः। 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 अन्तर्धौ येनादर्शनमिच्छति। अन्तर्धौ येनादर्शनमिच्छति। अन्तर्धौ येनादर्शनमिच्छति। आख्यातोपयोगे। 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 जनिकर्तुः प्रकृतिः। जनिकर्तुः प्रकृतिः। जनिकर्तुः प्रकृतिः। भुवः प्रभवः। भुवः प्रभवः। भुवः प्रभवः। कर्मणा यमभिप्रैति स सम्प्रदानम्। कर्मणा यमभिप्रैति स सम्प्रदानम्। कर्मणा यमभिप्रैति स सम्प्रदानम्। रुच्यर्थानां प्रीयमाणः। रुच्यर्थानां प्रीयमाणः। रुच्यर्थानां प्रीयमाणः। श्लाघन्हुंस्थाशपां नीप्स्यमानः। श्लाघन्हुंस्थाशपां नीप्स्यमानः। श्लाघन्हुंस्थाशपां नीप्स्यमानः। धारेरुत्तमर्णः। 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 स्पृहेरीप्सितः। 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 क्रुधद्रुहेर्ष्यासूयार्थानां यं प्रति कोपः। क्रुधद्रुहेर्ष्यासूयार्थानां यं प्रति कोपः। क्रुधद्रुहेर्ष्यासूयार्थानां यं प्रति कोपः। क्रुधद्रुहोरुपसृष्टयोः कर्म। क्रुधद्रुहोरुपसृष्टयोः कर्म। क्रुधद्रुहोरुपसृष्टयोः कर्म। राधीक्ष्योर्यस्य विप्रश्नः। राधीक्ष्योर्यस्य विप्रश्नः। राधीक्ष्योर्यस्य विप्रश्नः। प्रत्याङ्भ्यां स्रुवः पूर्वस्य कर्ता। प्रत्याङ्भ्यां श्रुवः पूर्वस्य कर्ता। प्रत्याङ्भ्यां श्रुवः पूर्वस्य कर्ता।